మురారి పంచరత్న స్తోత్రం. యత్సేవనేన పితృమాతృసహోదరాణం చిత్తం న మోహమహిమా మలినం కరోతి ఇత్తం సమీక్ష్య తవ భక్తజనాన్ మురారే మూకోస్మి తేంగ్రికమలం తదదీవ ధన్యం. ఏ ఏ విలగ్రమనసః సుఖమాప్తు కామాః ते ते भवन्ति जगदुद्भवमोहशून्याः दृष्टा विनष्टधनधान्यगृहान् मुरारे मूकोऽस्मि तेऽङ्घ्रिकमलं तदतीव धन्यं. वस्त्राणि दिग्वलयमावसति श्मशाने पात्रं कपालमपि मुण्डविभूषणानि रुद्रे प्रसादमचलं तव वीक्ष्य शौरे मूकोऽस्मि तेऽङ्घ्रिकमलं तदतीव धन्यं. यत्कीर्तिगायनपरस्य विधातृसूनोः कौपीनमैनमजिनं विपुलां विभूतिं स्वस्वार्थदिग्भ्रमणमीक्षतु सार्वकालं मूकोऽस्मि तेऽङ्घ्रिकमलं तवदीव धन्यं. यद्वीक्षणे धृतिधियामशनं फलादि वासोऽपि निर्जिनवने गिरिकन्दरासु वासांसि वल्कलमयानि विलोक्य चैवं मूकोऽस्मि तेऽङ्घ्रिकमलं तदतीव धन्यं. स्तोत्रं पदाम्बुजस्यैतच्छीशस्य विचितेन्द्रियः पठित्वा तत्पदं याति श्लोकार्थज्ञस्तु यो नरः इति मुरारिपञ्चरत्नम्.